ॐ त्वं करुणावतारोऽसि कोरोनाख्यविषाणुदृक् रुद्ररूपश्च संहर्ता भक्तानामभयङ्करः मृत्युञ्जय महादेव कोरोनाख्याद्विषाणुतः मृत्योरपि महामृत्यो पाहि मां शरणागतम् मांसाहारात् समुत्पन्नान् जगत्संहारकारकात् करुणाख्याद्विषाणोर्मां रक्ष रक्ष महेश्वरः। चीनदेशे जनिं लब्ध्वा भूमो विश्वप्रसर्पतः जनातङ्काद्विषाणोर्मां सर्वतः पाहि शङ्करः। बालकृष्णः स्मरन्स्त्वां वैकालकूटं न्यपादहो न ममाराभर्कः शम्भो ततस्त्वां शरणं गतः। समुद्रमथनोद्भूतात् कालकूटाच्च बिभ्यतः त्वय्येव रक्षिता देवा देव देव जगत्पते। परक्षेत्रे चिकित्सोऽयं महामारो भयङ्करः भीषयति जनान् सर्वान् भवत्राता महेश्वरः। वैद्या वैज्ञानिका विश्वे परास्ताश्च चिकित्सकाः आतङ्किता निरीक्षन्ते त्रातारं त्वामुमेश्वरः। रक्ष रक्ष महादेव त्रायस्व जगदीश्वरः। पाहि पाहि प्रपन्नं मां कोरोनाख्याद्विषाणुतः। नान्यं त्वदभयं जाने भीतानां भीतिनाशकृत् अतस्त्वां शरणं यातं भीतं पाहि महेश्वरः। महायोगिन् महादेव कोरोनाख्यं विषाणुकम् संविनाश्य जनान् रक्ष तव भक्तान् विशेषतः। मांसाहारं सुरापानां कामं संहरतादयम् कोरोनाख्यो विषाणोऽस्तु मां हिंस्या शिवसेवकान्। भिक्षुयोगेश्वरानन्दकृतं 12 पद्यकं जनः पठन् रक्षणीयः त्वय्येव परमेश्वरः। महादेवार्पणमस्तु।